श्री ऋण विमोचन महागणपति स्तोत्रम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं श्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तं एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं श्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तं एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं श्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तं एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं श्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तं एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्रवणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति।